ॐ सच्चिदानन्दं केवलं करुणाकरम् करुणा करुण। ॐ सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् करुणा करुणा करुण। ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो बुद्धे भावानाम नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तं प्रणाताखिलमङ्गलं ज्ञानेकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरूर्मूलं बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो साक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्तिमार्गिणो मुक्ति सोपानसुलभाकृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः ज्ञानभक्तिरसं यस्य यद्भक्तिरज्ञानभास्वते तद्वैकपरं वन्दे ज्ञानदेवं पुनः पुनः दृष्टि कृपावती यस्य नित्यम् पीयूषवर्षिणि घृतं वन्दे ज्ञानदेवं पुनःपुनः सुधाविजयिनीतापो शमनीलोकपावनी भारतीयस्य तं वन्दे ज्ञानदेवं पुनः भावार्थदीपकायस्य अमृभावामृतजीवनी तं बुद्धिभास्करं वन्दे ज्ञानदेवं पुनः पुनः शरीरदिन्दुमज्ञानं कमलायतलोचनं पद्मासनस्थं वन्दे ज्ञानदेवं पुनः पुनः प्रसन्नपरमादारं वरदं सुस्मिताननम् अलान्दीवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सर्वभूतानां मातर पितर प्रभु प्रेमल वत्सल वंदे ज्ञानदेव पुनः पुनः बुद्धि नद्या शरत् प्रग्रह जितवा जापता वंदे ज्ञानदेव पुनः पुनः हेतात शिशोरमाता हेता चित्तशुद्धिसमाधानं बुद्धे स्थैर्य सदास्तु मे बुद्धिरस्थैर्य सदास्तु मे ॐ न महिति ॐ ओम सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् करुणा करुण। ॐ सद्गुरुं सच्चिदानन्दम् केवलं करुणाकरं ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो बुद्धे भावानाम नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तं प्रणाताखिलमङ्गलं ज्ञानेकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरोर्मूलं बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो हरिः साक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्तिमार्गिणो मुक्ति सोपानसुलभाकृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः यस्य यद्भक्तिरज्ञानभास्वते तद्वैकपरं वन्दे ज्ञानदेवं पुनः पुनः दृष्टि कृपावती यस्य नित्यम् पीयूषवर्षणि नताश्रयाङ्घृतं वन्दे ज्ञानदेवं पुनः पुनः सुधाविजयिनीताप शमनी शमनीलोकपावनी भारतीयस्य तं वन्दे ज्ञानदेवं पुनः पुनः भावार्थदीपुकायस्य तमृभावामृतजीवनी तं बुद्धिभास्करं वन्दे ज्ञानदेवं पुनः पुनः शरीरदिन्दुमज्ञानं कमलायतलोचनम् पद्मासनस्थं वन्दे ज्ञानदेवं पुनः पुनः प्रसन्नपरमादारं वरदं सुस्मिताननम् अलान्दीवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सद्हृदं सर्वभूतानां मातरं पितरं प्रभुं प्रेमलं वत्सलं वन्दे ज्ञानदेवं पुनः पुनः बुद्धि नद्या शरत्म प्रग्रह जितवाज पापता हर वंदे ज्ञानदेव पुनः पुनः हेतात शिशोरमाता स्वयंता बुद्धे बुद्धेस्थर्य सदास्त बुद्धिस्थर्य सदास्त सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो बुद्धि भावानाम नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तं प्रणाताखिलमङ्गलं ज्ञानेकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरोर्मूलं बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो हरिसाक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्ति निवृत्तिमार्गिणो मुक्ति सोपानसुलभाकृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः ज्ञानभक्तिरसं यस्य यद्भक्तिरज्ञानभास्वते तद्वैकपरं वन्दे ज्ञानदेवं पुनः पुनः दृष्टे कृपावती यस्य नित्यं पीयूषवर्षणि नताश्रयाङ्घृतं वन्दे ज्ञानदेवं पुनःपुनः सुधाविजयिनीतापशमनीलोकपावनी भारतीयस्य तं वन्दे ज्ञानदेवं पुनः पुनः भावार्थदीपका यस्य अमृभावामृतजीवनी अम्रु तं भास्करं वन्दे ज्ञानदेवं पुनः पुनः शरीरदिन्दुमज्ञानं कमलायतलोचनं पद्मासनस्थं वन्दे ज्ञानदेवं पुनः पुनः प्रसन्नपरमादारं वरदं सुस्मिताननम् लान्दीवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सदहृदं सर्वभूतानां मातरं पितरं प्रभुं प्रेमलं वत्सलं वन्दे ज्ञानदेवं पुनः पुनः बुद्धिनद्या शरत्कालं प्रग्रहं जितवाजिणः पापताहरं वन्दे ज्ञानदेवं पुनः पुनः हेतात भवोक्तम् शिशोर्माता स्वयं हिता चित्तशुद्धिसमाधानं बुद्धे स्थैर्य सदास्तु मे बुद्धिरस्थैर्य सदास्तु मे ॐ नमहिति ॐ ओम सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् करुणा करुणा करुण। सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो बुद्धे भावानाम नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तं प्रणाताखिलमङ्गलं ज्ञानेकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरोर्मूलं बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो हरिः साक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्तिमार्गिणो मुक्ति सोपानसुलभाकृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः यस्य यद्भक्तिरज्ञानभास्वते तद्वैकपरं वन्दे ज्ञानदेवं पुनः पुनः दृष्टि यस्य नित्यं पीयूषवर्षिणि नताश्रयाङ्घृतं वन्दे ज्ञानदेवं पुनः पुनः सुधाविजयिनीतापो भारती भारतीयस्य तं वन्दे ज्ञानदेवं पुनःपुनः भावार्थदीपुका यस्य अमृभावामृतजीवनी तं बुद्धिभास्करं वन्दे ज्ञानदेवं पुनः पुनः कमलायतलोचनं पद्मासनस्थं वन्दे ज्ञानदेवं पुनःपुनः प्रसन्नपरमादारं वरदं सुस्मिताननं हलान्दीवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सदहृदं सर्वभूतानां मातरं पितरं प्रभुम् प्रेमलं वत्सलं वन्दे ज्ञानदेवं पुनः पुनः बुद्धिनद्या शरत्कालं प्रग्रहं जितवाजुणः पापताहरं वन्दे ज्ञानदेवं पुनः पुनः हेतात भवोक्तं शिशोर्माता स्वयं हिता चित्तशुद्धिसमाधानम् बुद्धे स्थैर्य सदास्तु मे बुद्धिरस्थैर्य सदास्तु मे ॐ न महिते ॐ सद्गुरुं सचितानन्दं केवलं करुणाकरम् ॐ सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो भावा भावानाम नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तम् प्रणाताखिलमङ्गलम् ज्ञानैकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरोर्मूलं बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो हरिः साक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्तिमार्गिणो मुक्ति कृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः ज्ञानभक्तिरसंयस्य यद्भक्तिरज्ञानभास्वते तद्वैकपरं वन्दे ज्ञानदेवं पुनःपुनः दृष्टि कृपावती यस्य नित्यं पीयूषवर्षणि नताश्रयाङ्घृतं वन्दे ज्ञानदेवं पुनः पुनः शमनीलोकपावणि शमनीलोकपावनी भारतीयस्य तं वन्दे ज्ञानदेवं पुनः पुनः भावार्थदीपकायस्य तमृभावामृतजीवनी तं बुद्धिभास्करं वन्दे ज्ञानदेवं पुनः पुनः शरीरदिन्दुमज्ञानं कमलायतलोचनं पद्मासनस्थं वन्दे ज्ञानदेवं पुनः पुनः प्रसन्न परमादारं वरदं सुस्मिताननं अलान्दीवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सदहृदं सर्वभूतानां मातरं पितरं प्रभुं प्रेमलं वत्सलं वन्दे ज्ञानदेवं पुनः पुनः बुद्धिनद्या शरत्कालम् प्रग्रह जिति पापता हर वंदे ज्ञानदेव पुनः पुनः हेतात शिशोरमाता स्वयंता बुद्धे बुद्धिस्थर्य सदास्तु मे बुद्धिस्थैर्य सदास्त मे ओं नमी सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो बुद्धे भावानाम नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तं प्रणाताखिलमङ्गलं ज्ञानेकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरोर्मूलम् बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो हरिसाक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्तिमार्गिणो मुक्ति सोपानसुलभाकृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः ज्ञानभक्तिरसं यस्य यद्भक्तिरज्ञानभास्वते तद्वैकपरं वन्दे ज्ञानदेवं पुनः पुनः दृष्टि यस्य नित्यं पीयूषवर्षिणि नताश्रयाङ्घृतं वन्दे ज्ञानदेवं पुनः पुनः सुधाविजयिनीतापो भारती यस्य तं वन्दे ज्ञानदेवं पुनः पुनः भावार्थदीपकायस्य तमृभावामृतजीवनी तं बुद्धिभास्करं वन्दे ज्ञानदेवं पुनः पुनः शरीरदिन्दुमज्ञानं कमलायतलोचनं पद्मासनस्थं वन्दे ज्ञानदेवं पुनः पुनः प्रसन्नपरमादारं वरदं सुस्मिताननं फलादिवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सदहृदूताभु प्रेमल वत्सलम वंदे ज्ञानदेव पुनः पुनः बुद्धि नद्या शरत्म प्रग्रह जितवाजन पापता हर वंदे ज्ञानदेव पुनःपुन हेतातव शिशोरमाता स्वयं हिता। चित्तशुद्धिसमाधानं बुद्धेस्थैर्य सदास्तु मे बुद्धिरस्थैर्यसदास्तु मे ॐ न ओम इति ॐ सद्गुरुं सच्चिदानन्दं केवलं करुणाकरम् करुणा करुण। ॐ सद्गुरुं सच्चिदानन्दं केवलं करुणाकरं ज्ञानयोगेश्वरं वन्दे ज्ञानदेवं पुनः पुनः वामो बुद्धे नामतीतं परमेश्वरं निष्कलं सगुणं वन्दे ज्ञानदेवं पुनः पुनः निर्मलं सदहं शान्तं प्रणाताखिलमङ्गलं ज्ञानेकरूपिणं वन्दे ज्ञानदेवं पुनः पुनः भक्तकल्पतरोर्मूलं बीजं साधनसम्पदः सर्वलोकहितं वन्दे ज्ञानदेवं पुनः पुनः आविर्भूतो हरि साक्षात् पावने गौतमी तटे रूपेण यस्य तं वन्दे ज्ञानदेवं पुनः पुनः निवृत्तिमार्गिणो मुक्ति सोपानसुलभाकृता कृपया यस्य तं वन्दे ज्ञानदेवं पुनः पुनः ज्ञान भक्तिर संयक्तिरान भास्व तदर वंदे ज्ञानदेव पुनःपुन दृष्टिपावती वर्षणी वर्षिणी नताश्रयांघृृत वंदे ज्ञानदेव पुनः पुनः सुधा विजयनीताप शमनीलोकपावी भारतीयस्य तं वन्दे ज्ञानदेवं पुनः पुनः भावार्थदीपका यस्य तमृभावामृतजीवनी तं बुद्धिभास्करं वन्दे ज्ञानदेवं पुनः पुनः शरीरदिन्दुमज्ञानं कमलायतलोचनम् पद्मासनस्थं वन्दे ज्ञानदेवं पुनः पुनः प्रसन्नपरमादारं वरदं सुस्मिताननं फलादीवल्लभं वन्दे ज्ञानदेवं पुनः पुनः सदहृदं सर्वभूतानां मातरं पितरं प्रभुं प्रेमलं वत्सलं वन्दे ज्ञानदेवं पुनः पुनः बुद्धि नद्या शर काल प्रग्रह जितना पापता हर वंदे ज्ञानदेव पुनः पुनः हेतात शुद्धि स्वयंता बुद्धे बुद्धेस्थर्य सदास्त मे बुद्धिस्थर्य सदास्त ॐ नमहिते